भगवद्गीता पन्नवाध्यायमु तमिदवश्लोकम् अथ चित्तं समाधातु न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं न स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित्तम् समाधाथुन् न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुन् न स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अत चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि धनञ्जय अथ चित्तं समाधातु न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि धनञ्जय अथ चित्तं समाधातु न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् चित्तं समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुं न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अत चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातु न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् क्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तम् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अत चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातु न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् क्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अत चित्तं समाधातु न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् क्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अत चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं मयि शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित्तं समाधातुं न स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अत चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि धनञ्जय अथ चित्तं समाधातु न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् चित्तं समाधातु न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं मयि शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन्धनञ्जया अथ चित् चित्तं समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित् समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित् समाधातु न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अत चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामि प्तुन्धनञ्जया अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक् क्नोषिमयिस्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तं समाधातुं न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुन् धनञ्जय अथ चित्तम् चित्तं समाधाथुन् न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो चित्तं न स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातु न शक्नोषिमयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुन् न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अथ चित्तं समाधातुं न मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय